सौराष्ट्र सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिनी महाकालम् ओंकारं ममलेश्वरम् परल्या वैद्यनाथं च डाकिन्यां भीमशंकरं सेतुबंधे तु रामेशं नागेशं दारुकावने वाराणस्यं तु विश्ववेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं भुष्मेश्चो शिवालये एतानि ज्योतिर्लिंगानि साय प्रातः पठे नरो सत्म जन्मं कृतं पापं स्मरणेन चो विनश्यति सौराष्ट्र सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिनी महाकालम् ओंकारं ममलेश्वरम् परल्या वैद्यनाथं च डाकिन्यां भीमशंकरं सेतुबंधे तु रामेशं नागेशं दारुकावने वाराणस्यं तु विश्ववेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं भुष्मेश्चो शिवालये एतानि ज्योतिर्लिंगानि साय प्रातः पठे नरो सत्म जन्मं कृतं पापं स्मरणेन चो विनश्यति सौराष्ट्र सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिनी महाकालम् ओंकारं ममलेश्वरम् परल्या वैद्यनाथं च डाकिन्यां भीमशंकरं सेतुबंधे तु रामेशं नागेशं दारुकावने वाराणस्यं तु विश्ववेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं भुष्मेश्चो शिवालये एतानि ज्योतिर्लिंगानि साय प्रातः पठे नरो सत्म जन्मं कृतं पापं स्मरणेन चो विनश्यति सौराष्ट्र सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिनी महाकालम् ओंकारं ममलेश्वरम् परल्या वैद्यनाथं च डाकिन्यां भीमशंकरम् सेतुबंधे तु रामेशं नागेशं दारुकावने वाराणस्यं तु विश्ववेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं भुष्मेश्चो शिवालये एतानि ज्योतिर्लिंगानि साय प्रातः पठे नरो सत्म जन्मं कृतं पापं स्मरणेन चो विनश्यति सौराष्ट्र सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिनी महाकालम् ओंकारं ममलेश्वरम् परल्या वैद्यनाथं
चो डाकिन्यां भीमशंकरं सेतु बंधे तु रामेशं नागेशं दारुकावने वारणश्यं तु विश्ववेशं त्र्यंबकं गौतमी तटे हिमालये तु केदारं भुष्मेश्चं चो शिवालये एतानि ज्योतिर्लिंगानि साय प्रातः पठे नरो सत्न जन्मं कृतं पापं स्मरणेन चो विनश्यति।